श्री महालक्ष्मी अष्टकम् नमस्तेऽस्तु महामाये सुरपूजिते शङ्खचक्रगदाहस्ते महालक्ष्मीनमोऽस्तु ते नमस्ते गरुडारूढे दोलासुरभयङ्करी सर्वपापहरे देवी महालक्ष्मीनमोऽस्तु ते सर्वज्ञे सर्ववरदे सर्वदुष्टभयङ्करी सर्वदुःखहरे देवी महालक्ष्मी नमोस्तु ते सिद्धिबुद्धिप्रदे देवी भुक्तिमुक्तिप्रदायिनी मन्त्रमूर्ते सदा देवी महालक्ष्मी नमोस्तु ते आद्यन्तरहिते देवी आदिशक्तिमहेश्वरी योगज्ञे योगसम्भूते महालक्ष्मीनमोऽस्तु ते स्थूलसूक्ष्ममहारौद्रे महाशक्तिमहोदरे महापापहरे देवी महालक्ष्मीनमोस्तु ते पद्मासनस्थिते देवी परब्रह्मस्वरूपिणी परब्रह्मस्वरूपिणि परमेशिजगन्मातः महालक्ष्मीनमोऽस्तु ते श्वेताम्बरधरे देवी नानालङ्कारभूषिते जगत्स्थिते जगन्मातः महालक्ष्मीनमोऽस्तु ते महालक्ष्म्यष्टकं स्तोत्रं यः पठेद्भक्तिमान्नरः सर्वसिद्धिमवाप्नोति राज्यं प्राप्नोति सर्वदा एककाले का पटे नित्यम् महापापविनाशनं द्विकालं ह्यः पठे नित्यं धनधान्यसमन्वितः त्रिकालं ह्यः पठे नित्यं महाशत्रुविनाशनं महालक्ष्मीर्भवे नित्यं प्रसन्ना प्रसन्नावरदाशुभा